लोमपादनृपतेर्मनुनन्दनस्य जाया बभूव सुरुचिर्नितरामभीष्टा अन्यासु नीतिरिति भर्तुरनादृता सा त्वामेव नित्यमगदिः शरणं गताभूत्। अङ्के पितुः सुरुचिपुत्रकमुत्तमं तं दृष्ट्वा ध्रुवः किल सुनीतिसुतोऽधिरोक्ष्यन् आचिक्षिभे किल शिशु सुतरां सुरुच्या दुस्सन्त्यजा खलु भवद्विमुखैरसूया। त्वन्मोहिते पितरि पश्यति दारवश्ये दूरं दुरुक्तिनिगदः सगतो निजाम्बां सापि स्वकर्मगतिसन्तरणाय पुंसां त्वत्पादमेव शरणं शिशवे शशंस। आकर्ण्यसोऽपि भवदर्चननिश्चितात्मा मानी निरेत्य नगरात् किल पञ्चवर्षः सन्तृष्टनारदनिवेदितमन्त्रमार्गः त्वामारराधतपसा मधुकाननान्ते ताते विषण्णहृदये नगरीं गतेन श्रीनारदेन परिसान्त्वितचित्तवृत्तौ बालस्त्वदर्पितमनाक्रमवर्धितेन निन्ये कठोरतपसा किल पञ्चमासान्। तावत्तपोबलनिरुच्छ्वसिते दिगन्ते देवार्तितस्त्वमुदयत्करुणाद्रचेताः त्वद्रूपचित्रसनिलीनमते पुरस्ताद् आविर्बभूवित विभो गरुडाधिरूढः। त्वद्दर्शनप्रमदभारतरङ्गितं तं दृग्भ्यां निमग्नमिव रूपरसायने ते तुष्टूषमाणमवगम्य कपोलदेशे सम्पृष्टवान् असिधरेण तदा दरेण। तावद्विबोधविमलं प्रणुवन्तमेनम् आभाषतास्त्वमवगम्य तदीयभावं राज्यं चिरं समनुभूय भजस्व भूयः सर्वोत्तरं ध्रुवपदं विनिवृत्तिहीनम् इत्यूचुषि त्वयि गते नृपनन्दनोऽसौ आनन्दिता किल जनो नगरीमुपेदः। रेमे चिरं भवदनुग्रहपूर्णकामः ताते गते च वनमादृत राज्यभारः। यक्षेण देवनिहते पुनरुत्तमेऽस्मिन् यक्षैः स युद्धनिरतो विरतो मनुक्त्या शान्त्या प्रसन्नहृदयादनदादुपेदात् त्वद्भक्तिमेव सुदृढाम् अवृणोन्महात्मा। अन्ते भवत्पुरुषनीतविमानयातः मात्रा समं ध्रुवपदे मुदितो यमास्ते एवं स्वभृत्य जनपालनलोलधिस्त्वं वातालयाधिप निरुन्धि ममामयौघान्। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।